काव्य प्रकाशस्य दशमे उल्लासे एतावत् यावत् ऊनषष्टिः अर्थालंकाराः निरूपिताः। इदानीम् अवसरः वर्तते एषाम् अलंकाराणां क्वचित् संसृष्टिः भवति, संकरश्च भवति। दशमे उल्लासे अर्थगताः एव अलंकाराः निरूपिताः। नवमे उल्लासे शब्दालंकाराः अपि काव्यप्रकाशकृता प्रतिपादिताः सन्ति। अद्य अलंकाराणां संसृष्टेः संकरस्य च यः विचारः भवति तत्र केवलम् अर्थालंकारम् एव आश्रित्य न भवति, यतो हि संसृष्टिः संकरो वा शब्दालंकाराणामपि भवति। केवलानां शब्दालंकाराणां भवति, केवलानाम् अर्थालंकाराणां भवति, एवं च शब्दार्थालंकारयोः अपि भवति। तत्र तिलतण्डुल न्यायेन यत्र अलंकाराणाम् एकस्मिन् पद्यरूपे वाक्यरूपे वा आश्रये संबंधः भवति, तत्र संसृष्टिः स्वीक्रियते। तिलेन तिलैः वा मिश्रिताः तण्डुलाः यदा भवन्ति तर्हि तेषां मिश्रणे तिलाः तण्डुलाश्च भिन्नरूपेण स्पष्टतया प्रतीयन्ते। तस्मिन् मिश्रणे तिलानां तण्डुलानां च भेदः स्फुटतया प्रतीयते। तथैव यत्र वाक्ये यत्र श्लोके वा अनेकेषाम् अलंकाराणां संबंधस्तु भवति, किन्तु तिलतण्डुलवत् निरपेक्षत्वेन पृथग् रूपेण ते अलंकाराः यत्र प्रतीयन्ते तत्र संसृष्टिः स्वीक्रियते। किन्तु यत्र अलंकाराणां मेलनं नीरक्षीरवत् भवति तत्र संकरः स्वीक्रियते। नीरेण जलेन मिश्रितं यदा क्षीरं दुग्धं भवति
तदा तत्र मिश्रणे दुग्धजलयोः भेदः न प्रतीयते। तत्र दुग्धजलयोः निरपेक्षता न भवति, किंतु संसृष्टौ तिलतण्डुल मिश्रणे वा तिलतण्डुलानां निरपेक्षता भवति। तिलैः तण्डुलस्य कश्चन उपकारः न क्रियते, एवं तण्डुलैः तिलस्य कश्चन उपकारः न क्रियते। किंतु नीरक्षीर मिश्रणे नीरेण क्षीरस्य उपकारः क्रियते, क्षीरेण नीरस्य च उपकारः क्रियते। क्षीरस्य संसर्गेण नीरमपि क्षीरस्यैव मूल्येन विक्रीयते। दुग्धस्य यत् मूल्यं भवति तदेव मूल्यं तत्संश्लिष्टस्य जलस्यापि भवति। एवं क्षीरेण नीरस्य मूल्यं वर्धितं, क्षीरं नीरस्य उपकारकं जातम्, एवं उपकार्योपकारक भावः तत्र भवति। एवमेव यदा जलमिश्रितं दुग्धं चुल्यां स्थाप्यते तदा जलमेव पूर्वं शुष्यति। जलं दुग्धस्य रक्षणार्थं आत्मानम् एव वाष्पीकृत्य विनाशयति। तत्र जलेन उपकृतं क्षीरं भवति। पुनः जले दग्धे सति क्षीरं यदा पात्रे वृद्धं सत् अग्नौ आत्मानं पातयितुम् इच्छति, स्वमित्रस्य नीरस्य वियोगेन आत्महत्यां चिकीर्षति। तदा पुनः तत्र दुग्धस्य नाशः न भवेत्, अतः जलं तत्र दीयते। एवं जलेन पुनः क्षीरस्य रक्षा क्रियते। एतादृशः अभिप्रायः मैत्री शतामीदृशी इति नीतिश्लोके प्रसिद्धं वर्तते। एवं नीरक्षीरन्यायेन अलंकाराणां यत्र मेलनं परस्पर सापेक्षता तत्र भेदस्य अस्पष्टता च तत्र संकरः भवति। किंतु तिलतण्डुलन्यायेन यत्र अलंकाराणां समवायः संबंधः भवति तत्र संसृष्टिः स्वीक्रियते। एतदेव संसृष्टि विषये काव्य प्रकाशकृता उच्यते। श्रेष्ठा संसृष्टिरेतेषां भेदेन यदिह स्थितिः। एतेषां पूर्वप्रदर्शितानाम् अलंकाराणां सा संसृष्टिः संसर्ग रूपा
संसृष्टि इष्टा भवति अभिमता भवति यत् इह भेदेन स्थितिः भवति भेदेन प्रतीयमानतया भिन्नत्वेनैव ज्ञायमानतया यत्र एतेषां पूर्वप्रदर्शितानाम् अलङ्काराणां सम्बन्धः तत्र संसृष्टिः भवति। अर्थात भेदेन प्रतीयमानानाम् अलङ्काराणाम् एकस्मिन् वाक्ये एकस्मिन् श्लोके वा यः संसर्गः संबंधः ससंबंधः संसृष्टिः उच्यते। तदेव वृत्तौ प्रतिपादितम् अस्ति एतेषां समनन्तरम् एव उक्तस्वरूपाणां यथासंभवम् अन्योन्यनिरपेक्षतया यत् एकत्र एकस्मिन् शब्दभागे अर्थविषये उभयत्र वा अवस्थानं यत् भवति सा संसृष्टि भवति। सा संसृष्टि एकार्थ समवाय स्वभावा एकस्मिन् अर्थे समवायः संबंधः स्वभावः वर्तते यस्याः सा संसृष्टि भवति। अर्थात समवाय रूप संबंध रूपा इयं संसृष्टिः भवति। अत्र समवाय शब्दः संबंधस्य बोधकः न तु अयुत सिद्धयोः यः नित्यः संबंधः तस्य बोधकः वर्तते। एषा संसृष्टिः त्रिधा भवितुम् अर्हति। क्वचित् द्वयोः शब्दालंकारयोः संसृष्टिः भवति, क्वचित् द्वयोः अर्थालंकारयोः संसृष्टिः भवति, क्वचित् च शब्दार्थालंकारयोः संसृष्टिः भवति। एवं संसृष्टिः त्रिधा विभक्तुं शक्यते। तत्र शब्दालंकारयोः द्वयोः शब्दालंकारयोः संसृष्टिः उदाह्रियते। तत्र पद्यं वर्तते शिशुपालवधस्य षष्ठ सर्गस्य यत्र ऋतुवर्णने भ्रमरेण व्याकुलितायाः कस्याश्चन नायिकायाः वर्णनम् अस्ति। श्लोकः वर्तते वदन सौरभलोभ परिभ्रमद् भ्रमर संभ्रम संभृत शोभया चलितया विदधे कलमेखला कलकलोल कलोल दृशान्यया।
अत्र वर्णितं वर्तते यत् अन्यया कयाचित् नायिकया कलमेखला कलकलः विदधे। मेखला या वर्तते, रशना या वर्तते, कटिप्रदेशस्य आभूषणं यत् वर्तते, त मेखलायाः कलकलः, कलकल शब्दः, मेखलायाः शब्दः विदधे विहितः कृतः। मेखला कलकलः कीदृशः अस्ति तर्हि उच्यते कलः। मेखलायाः यः शब्दः वर्तते, कोलाहलः शब्दः, स शब्दः कलः अस्ति। मधुरः वर्तते, अस्पष्टश्च वर्तते। मधुरः अस्पष्टः शब्दः ध्वनिः कलकलः उच्यते। तो अन्यया नायिकया कलह जः वर्तते, मधुरः अव्यक्तः जः वर्तते, मेखलायाः कलकलः, कलकल शब्दः अर्थात मेखलायाः यः ध्वनिः, स ध्वनिः विदधे कृतः। सा कीदृशी वर्तते नायिका तर्हि उच्यते नायिका वर्तते पद्मिनी। अतः तस्याः मुखात् सुगन्धः, पद्मस्य सुगन्धः निःसरति। वदनस्य यत् सौरभं वर्तते, सुगन्धः, तस्य सुगन्धस्य लोभेन भ्रमरः तां नायिकाम् अनुगच्छति। भ्रमरानुगमनेन नायिकायाः शोभा काचन विलक्षणा भवति। वदन सौरभलोभ परिभ्रमद भ्रमर संभ्रम संभृत शोभया। वदनस्य मुखस्य यत् वर्तते सौरभम्, अद्भुतं सौगन्ध्यम्, अद्भुतः यः वर्तते सुगन्धः, तस्य लोभेन परिभ्रमन्तः, परितः भ्रमणं कुर्वन्तः ये सन्ति भ्रमराः, भृङ्गाः, तेषां भ्रमराणां यः वर्तते संभ्रमः, सम्यक् रूपेण भ्रमणम् अथवा तेभ्यः भ्रमरेभ्यः यः वर्तते संभ्रमः अर्थात भयं, नायिकायां भयं जातं, तेन संभृता वर्तते, पूर्णा वर्तते, उपचिता वर्तते शोभा यस्याः तया नायिकया कलमेखला कलकलः विदधे। पुनः कीदृश्या तर्हि चलितया, या भ्रमर भयेन चलिता वर्तते। पुनः अलकलोलदृशा, अलकैः
कुटिलकेशैः चूर्णकुन्तलैः लोलेयस्तः चञ्चलेयस्तः दृशौ यस्याः तया सा नायिका भ्रमर भयेन चलिता गतिमती वर्तते अलकाः तस्याः नयनयोः पतन्ति येन नयने चंचले भवतः। तो बदन सौरभ लोभ परिभ्रमद भ्रमर संभ्रम संवृत शोभया चलितया अलक लोल दृशा अन्यया नायिकया कलमेखला कलकलः विदधे। अत्र अनुप्रासालंकारः अस्ति। एकस्यैव वर्णस्य यदि पुनः पुनः असकृत आवृत्तिः भवति तदा वृत्त्यनुप्रासनामा लंकारः भवति। एवं अस्य पद्यस्य पूर्वार्धे भ वर्णस्य असकृत आवृत्तिः अस्ति। सौरभ लोभ परिभ्रम भ्रमर संभ्रम इत्यादौ भकारस्य आवृत्तिः अस्ति। एवं तृतीये चरणे चलितया विधये कलमेखला, पुनः चतुर्थे चरणे लकलोल दृशान्यया। अत्र ल वर्णस्य आवृत्तिः अस्ति। अतः अत्र वृत्त्यनुप्रासनामा लंकारः अस्ति। पुनश्च अत्रैव कलमेखला कलकलो, अत्र यदि ध्यानेन दृश्यते तर्हि लकलो लकलो इति शब्दद्वयं भवति। तो लकलो लकलो इति यमकालंकारः वर्तते। यमकालंकारे अनेकेषां व्यञ्जनानां स्वरेण सह क्रमिकावृत्तिः भवति। तत्र यमकालंकारे यदि बदन सौरभ लोभ इति पद्ये यमकालंकारस्य अनुप्रासालंकारस्य च संसृष्टिः अस्ति। क्वचित् अर्थगतयोः एव अलंकारयोः संसृष्टिः भवति। तस्य उदाहरणं लिम्पतीव तमोङ्गानि इति वर्तते। एतत् पद्यं पूर्वमपि विचारितम् अस्ति। अत्र वस्तुतः तमः अंधकारः अंगानि व्याप्नोति। तमसा अंगानां यत् व्यापनं वर्तते तत्र व्यापने लेपनस्य अभेदः उत्प्रेक्षितः अस्ति। एवं तमः नभसः आकाशात् अधः प्रसरति।
तमसः अधः प्रसरणे नभः कर्तृक अंजन कर्मक वर्षणस्य उत्प्रेक्षा कृता वर्तते यतः पूर्वार्धे वर्तते उत्प्रेक्षालंकारः। अस्य पद्यस्य उत्तरार्धे उक्तं यत् असतः पुरुषस्य सेवा यथा विफला भवति तथैव अंधकारेपि दृष्टिः विफला भवति, निष्प्रयोजना भवति। दृष्टेः नेत्रस्य फलं वर्तते दर्शनम्। अंधकारे कस्यचिदपि पदार्थस्य दर्शनं न भवति, अतः दृष्टिः विफला भवति। एवं असज्जनः यः पुरुषः तस्य कृता सेवा किमपि फलं न ददाति, अतः विफला वर्तते। अत्र उत्तरार्धे वर्तते उपमालंकारः। असत्पुरुष सेवा उपमानं वर्तते, दृष्टिः उपमेया वर्तते। इव शब्दः उपमावाचकः अस्ति। एवं विफलतां गता विफलतायाः प्राप्तिः निष्प्रयोजनतायाः प्राप्तिः निष्प्रयोजनत्वं साधारण धर्मः वर्तते। इत्थम् अस्मिन् पद्ये पूर्वार्धे उत्प्रेक्षा स्पष्ट रूपेण प्रतीयते, स्फुट रूपेण उत्प्रेक्षा प्रतीयते। उत्तरार्धे उपमायपि स्पष्ट रूपेण प्रतीयते। एवं यथा एकस्मिन् पात्रे तिलानां तण्डुलानां च यथा संसर्गः भवति, तथैव अत्र एक पद्यरूपे आश्रये द्वयोः उपमोत्प्रेक्षयोः अलंकारयोः अत्र संसर्गः वर्तते। भेदेन प्रत्ययश्च द्वयोः अलंकारयोः भवति। अनयोः अलंकारयोः परस्पर निरपेक्षता वर्तते, उपकार्योपकारक भावः नास्ति। एवं पद्यद्वयम् उदाहृत्य काव्य प्रकाश कृता। उच्यते पूर्वत्र परस्पर निरपेक्षौ यमकानुप्रासौ संसृष्टिं प्रयोजयतः। पूर्वस्मिन् श्लोके वदन सौरभ लोभ परिभ्रमद इत्यादि श्लोके परस्पर निरपेक्षौ यौ यमकानुप्रासौ तौ संसृष्टिं प्रयोजयतः। निरपेक्षयोः यमकानुप्रासयोः तत्र संसर्ग रूपा संबंध रूपा संसृष्टिः अस्ति। उत्तरत्र तु उत्तरस्मिन् श्लोके तु उपमोत्प्रेक्षे उपमा उत्प्रेक्षा च संसृष्टिं प्रयोजयतः। उपमोत्प्रेक्षा मूला संसृष्टिः अत्र अस्ति। एवं शब्दालंकार संसृष्टिः अर्थालंकार संसृष्टिश्च भवति। तृतीया संसृष्टिः उच्यते शब्दार्थालंकारयोः संसृष्टिः।
अत्र प्राकृत गाथा उदाहृता। सोणत्थि यत्थ गामे जो ए अंग इत्यादि प्राकृत गाथा अस्ति। संस्कृत छाया वर्तते स नास्त्यत्र ग्रामे ययेनां महमहायमान लावण्यां तरुणानां हृदय लुण्ठाकिं परिस्वक्कमानां निवारयति। अत्र कश्चित् वदति यत् अस्मिन् ग्रामे एका नायिका वर्तते यस्याः लावण्यम् उत्तरोत्तरं वर्धमानम् अस्ति सौन्दर्यं। तत् लावण्यं युवकानां कृते उत्सवः भवति। तरुणाः यदा तां पश्यन्ति तर्हि लावण्य दर्शनम् उत्सवः भवति तेषाम्। एषा या तरुणी वर्तते सा तरुणानां हृदयं हरति। हृदयानां वा लुण्ठाकी वर्तते। हृदयानां चौरयित्री वर्तते। हृदयानाम् एषा हरणकर्त्री अस्ति। यथा चौरः किमपि हरति तथैव एषा हरति। स्तेयकर्त्री वर्तते, हृदयस्तेयकर्त्री। पुनश्च एषा या वर्तते सा स्वसदृशं कंचनापि तरुणं न प्राप्नोति। तस्मात् कारणात् सा इतस्ततः भ्रमति, पुरुषान्तरे प्रवर्तते। अतः कश्चिदपि यत्र ग्रामे नास्ति यः एनां पुरुषान्तरात् निवर्तयेत् तस्स नास्ति अत्र ग्रामे। सः पुरुषः ग्रामे यत्र नास्ति जः एनां निवारयति, एनां नायिकां निवारयेत्। कीदृशीं नायिकां? तो महमहायमान लावण्यां। मह शब्दस्य अर्थः उत्सवः। मह उद्धवो उत्सवः। तर्हि महादपि महः उत्सवादपि उत्सवः महमहः वर्तते। तद्वत् महमहायमानम् उत्सवादपि अधिकतर उत्सववत् आचरत वर्तते। लावण्यं यस्याः तां तरुणानां हृदयस्य लुण्ठाकिं यः निवारयेत्। और पुनः परिस्वक्वमानामेनाम् इतस्ततः गच्छन्तीं परिस्वक्वमानां निवारयेत्। एतादृशी नायिका अस्मिन् ग्रामे अस्ति या तरुणानां हृदयं लुण्ठति, चोरयति। अस्याः लावण्यं तरुणानां कृते महादपि महः इव भवति। उत्सवादपि अधिकतरः उत्सवः महान् उत्सवः वर्तते अस्याः लावण्यम् इति वर्णितम्। अत्र
प्राकृत गाथायां सो नत्थी यत्थ इत्यत्र थकारानुप्रासः वर्तते। एवं च महमहन्त इत्यत्र अपि अनुप्रासालंकारः अस्ति। तर्हि अनुप्रास रूपः अत्र शब्दालंकारः वर्तते। एवं तरुण्यां तरुण हृदयस्य चौर्यकर्तृत्वस्य लुण्ठाकित्वस्य आरोपः अत्र कृतः वर्तते। चुराशीला एवं वर्तते, चौरी वर्तते, अतः लुण्ठाकत्वस्य तरुण्याम् आरोपात् अत्र रूपकालंकारः वर्तते। हृदय लुण्ठाक्या अभिन्ना लुण्ठाक्य भिन्ना ऐसा वर्तते। एवं हृदय लुण्ठाकिम इति स्थले रूपकम अर्थालंकारः वर्तते, अनुप्रासश्च वर्तते। अतः शब्दार्थालंकारयोः अत्र संसृष्टिः अस्ति। अत्र अनुप्रासः अपि भिन्नत्वेन पृथग् रूपेण प्रतीयते, रूपकम् अपि अनुप्रासात् पृथक्त्वेन प्रतीयते। अनयोः निरपेक्षत्वं वर्तते। तदेव उच्यते अत्र अनुप्रासो रूपकं च अन्योन्यानपेक्षे परस्पर निरपेक्षे स्तः। इत्थं परस्पर निरपेक्षयोः अलंकारयोः अलंकाराणां वा संसर्गः संबंधः संसृष्टिः भवति। यथा एकस्मिन् पात्रे परस्पर निरपेक्षाणां तिलानां तण्डुलानां च संयोगः भवति। अग्रे आधारः उच्यते संसर्गः कुत्र येषां भवति। तर्हि उच्यते संसर्गश्च तयोः अलंकारयोः संसर्गः संबंधः वाक्ये छंदसी वा समवेतत्वात्। तो वाक्ये एकस्मिन् वाक्ये अपि द्वयोः अलंकारयोः समवायः अर्थात संबंधः संभवति। अथवा छंदसी पद्ये चतुष्पादात्मके श्लोके समवेतत्वात् वा संसर्गः भवति। इत्थं संसृष्टि विषये एतदेव निष्कर्षतः वक्तुं शक्यते यत् एकं वाक्यं भवेत् अथवा पद्यं भवेत्। एकस्मिन् पद्ये नाना वाक्यानि भवितुम् अर्हन्ति।
तो नाना पद वाक्यानि यदि भवन्ति तर्हि भवन्तु, किन्तु पद्यत्वेन तत्र एकत्वं स्वीक्रियते। अतः एकस्मिन् पद्ये अथवा एकस्मिन् वाक्ये योग्यता कांक्षा सन्निधिमतां पदानां समूह रूपे वाक्ये च निरपेक्षयो अलंकारयोः संसर्गः ऐकाधिकरण्यं संसृष्टिः उच्यते। ऐसा संसृष्टि काव्य प्रकाश कृता त्रिधा दर्शिता शब्दालंकार संसृष्टि, अर्थालंकार संसृष्टि, शब्दार्थालंकार संसृष्टिश्च। एवं अद्य संसृष्टि विषये यथा बुद्धिबलम् उक्तम् अंतिमः वर्तते यत्र शंकरः, तस्य शंकरस्य प्रतिपादनम् अग्रे आगामिनि दिने भविष्यति। एवं आगामिनि दिने एष काव्य प्रकाशस्य दशमोल्लासः यः वर्तते तत्रत्यानाम् अलंकाराणां विषये प्रतिपादनं पूर्णताम् एष्यति। अद्य एतावदेव।